धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमस्ते यतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। नमः संस्कृताय। श्रूयते मम शब्दः? महोदय श्रूयते। अद्य अन्ये कुत्र गतवन्तः? नागतवन्तः? कथम्? पूर्वस्मिन् दिवसे वर्गे सर्वे आगतवन्तः आसन्? आं महोदय। आं महोदय सर्वे वर्गम् आगतवन्तः। अद्य कथं ते अनुपस्थिताः? पूर्वस्मिन् दिवसे महोदय किं पाठितवान्? हरि ओम्। मम शब्दः श्रूयते? आत्मपरिचय महोदय। आत्मपरिचयं पाठितवान्। पूर्वस्मिन् दिवसे यः महोदयः पाठितवान् तस्य महोदयस्य नाम किम् आसीत्? अमित कुमार साहू महोदय। श्रीयुक्त अमित कुमार अमित साहू। कुमार साहू तो सः तु अहमेव अस्मि। न, अहं तन्न वदामि। शनिवासरे कः पाठितवान्? शनिवासरे कः पाठितवान्? शुभदीप महोदय। श्रीयुक्त शुभदीप महोदय। शनिवासरे शुभदीप महोदय पाठितवान्। आं महोदय। शनिवासरे महोदयः पाठितवान्। शनिवासरे शुभदीप महोदयः किं पाठितवान्? पाठितवान्। सम्यक्। शुभदीप महोदयः किं पाठितवान्? वाक्यगठन विषये वर्गं भवति स्म। वाक्यगठन विषये वाक्यगठनविषये वर्गं स्वीकृतवान्। वाक्यगठनविषये वर्गं स्वीकृतवान्। वासुदेव महोदयं जानाति? आं महोदयः। आं महोदयः न भवति, यतोहि भवान् मां সম্বোধি खलु। मम सम्बोधनं करोति न वा? তুমি তো আমার সম্বোধন করছো, তাই না? তাই महोदयः भवति महोदय, तत्र विसर्गः नास्ति। अवगतवन्तः? यथा रामः, तस्य सम्बोधने भोः राम। देवदत्तः, तस्य सम्बोधने भोः देवदत्त। तुहिनः, तस्य सम्बोधने भोः तुहिन। तथैव महोदयः, तस्य सम्बोधने भोः महोदय। अवगतवान्? तुहिनः? आम्। तुहिनः अवगतवान्? तुहिनः अवगतवान्? तुहिनः अवगतवान्? तर्हि वासुदेव महोदयं भवन्तः जानन्ति। वासुदेव महोदयः किं पाठितवान्?
कथा कथां पाठितवान् वासुदेव महोदय कथां पाठितवान् वासुदेव भवन्तः कथां कृतवन्तः कथं कृतवन्तः न श्रूयते महोदय न श्रूयते। हरि ओम् शब्दः नागच्छति। इदानीम् आगच्छति। सम्यक्। वासुदेव महोदयः कां कथां पाठितवान्? वासुदेव महोदय कां कथां पाठितवान्? दीपान्विता भगिनी, दीपान्विता भगिनी, हरि ओम्। भवती शृणोति? मम शब्दं शृणोति? सम्यक्। पश्यन्तु, मम वर्गः अस्ति सम्भाषणवर्गः। अस्मिन् वर्गे वयं वार्तालापं कुर्मः, सम्भाषणं कुर्मः, परस्परं वार्तालापं सम्भाषणं कुर्मः। अत्र कोऽपि तूष्णीं न भविष्यति। सर्वे अत्र सम्भाषमाणाः भविष्यन्ति। अतः भवन्तः सर्वे किमपि संस्कृतं वदन्तु इति अहं प्रार्थयामि। अतः अहं पृच्छामि, भवन्तः उत्तरं प्रयच्छन्तु। हरि ओम्। दीपान्विता भगिनी, वासुदेव महोदयः कां कथां पाठितवान्? स्मरति? हरि ओम्। हमार कथा, हाँ, कां कथावान्? वायुषस्य कथा वायसस्य कथां पाठितवान्। बहु सम्यक्। भवन्तः सर्वे वायसकथां श्रुतवन्तः? आम् महोदय। वायसस्य कथां श्रुतवन्तः। कथायाः सारं भवन्तः वक्तुं शक्नुवन्ति? कथायाः सारं, कथासारः कः आसीत्? वक्तुं शक्नुवन्ति? तुहिनः, भवान् तूष्णीं कथमस्ति? शक्नोमि, परन्तु भवती वदन्ति किञ्चित् क्लेशम् अनुभवामि। क्लेशः भवतु नाम, क्लेशस्य दूरीकरणाय एव अहम् अस्मि। अहम् अत्र वर्गे उपस्थितः अस्मि। अहं जानामि सर्वेषां क्लेशः भविष्यति। क्लेशः भवतु, परन्तु भवन्तः संस्कृतं वदन्तु न वा? भवतां क्लेशः यथा न स्यात्, भवतां सारल्यं यथा स्यात्, तदर्थम् अहम् अस्मि। भवन्तः मुखम् उद्घाटयन्तु, तदानीं भवतां किं भविष्यति? भवतां सम्भाषणे तत्र सरलता भविष्यति, सारल्यम् आगमिष्यति। अवगतवन्तः? अतः अयं वर्गः अस्ति अस्माकं सम्भाषणवर्गः। सम्भाषणवर्गे वयं केवलं सम्भाषणं कुर्मः, परस्परं वार्तालापं कुर्मः। होराद्वयं यावत् वयं संस्कृतवातावरणं निर्मयामः। अवगतवन्तः? अवगच्छामि महोदय। सम्यक्। आदौ भवती एव वदतु। एकस्मिन् वृक्षे कस्यचित् वृक्षे
एकः कस्यचित् वृक्षे न भवति, कस्मिंश्चित् वृक्षे, कस् कस्मिंश्चित् वृक्षे। कस्मिंश्चित् वृक्षे एकः वायसः तिष्ठति यदा तिष्ठति स्म। तिष्ठति स्म यदा स वायसः खाद्यवस्तु अन्वेषणार्थम् अन्यत्र गच्छति स्म तदा कोऽपि अहि तस्मिन् कोटरे गत्वा वायसस्य वायसस्य शिशु इति किं वदति वायसस्य अपत्यम्, अपत्यं अपत्यं शिशुः आसीत्। वायसस्य अपत्यं खादति स्म एवं खादति स्म। पश्यतु पश्यतु, अहमत्र किञ्चित् वदामि। अस्तु दीर्घं वाक्यं उक्तवती अस्ति, दीर्घं वाक्यं उक्तवती। पुनः वदतु एकवारं। सम्यक् न श्रूयते महोदय क्लेशः भवति वा? आम् नेट्वर्क् सम्यक् एव अस्ति। इदानीं श्रूयते? इदानीं श्रूयते भवती किम् उक्तवती एकवारं वदतु। भवती यद् वाक्यम् उक्तवती आम् तं वाक्यम् एकवारं पुनः वदतु। अस्तु कस्मिंश्चित् वृक्षस्य कोटरे एकः वायसः वसति स्म वायसः यदा एकः वायसः वसति स्म वायसः यदा खाद्य अन्वेषणार्थम् अन्यत्र गच्छति स्म तदा एकः अहि आगत्य तस्मात् कोटरात् वायसस्य अपत्यं खादति स्म अस्तु, खादति स्म। अस्तु, अनन्तरं वदतु। एवं दृष्ट्वा वायसः हताशः अभवत् तदर्थं सः हताशा न भवति, खेदम्। एतद् दृष्ट्वा वायसः खेदम् अनुभूतवान्। एतद् दृष्ट्वा वायसः खेदम् अनुभवति अनुभूतवान् तदा सः साहाय्यार्थं ज्येष्ठवायसः समीपे गच्छति स्म ततः सः साहाय्यार्थं ज्येष्ठस्य वायसस्य समीपम् अस्तु गतवान्। तदा वायसः साहाय्यार्थं ज्येष्ठस्य वायसस्य समीपे गतवान् ज्येष्ठवायसः तदा एकः उपायः अवदत् ज्येष्ठः वायसः तदा एकम् उपायम् अवदत्। ज्येष्ठः वायसः तदा एकम् उपायम् अवदत् एकदा यदा राजकुमारी नद्यां स्नानार्थं गतवती तत्रतः वायसः राजकुमार्याः ततः न भवति, अस्तु ततः राजकुमार्याः आहरणं नीत्वा तस्मिन् वृक्षस्य कोटरे
क्षिप्तवान् हम्म। एतद् दृष्ट्वा तस्य वृक्षस्य कोटरे, तस्य वृक्षस्य तस्मिन् वृक्षस्य, तस्य वृक्षस्य, हाँ, तस्य वृक्षस्य कोटरे क्षिप्तवान्। आम्। तस्य वृक्षस्य कोटरे क्षिप्तवान् एतद् दृष्ट्वा हम्म। राज राजप्रहर्या त- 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 तस्मिन् तस्य वृक्षस्य निकटे गतवन्तः राजप्रहरिणः द्वाररक्षकस्य दृष्टिः वायसस्य उपरि गता। हम्म? द्वाररक्षकस्य, द्वारं यः रक्षति सः द्वाररक्षकः। द्वाररक्षकस्य दृष्टिः वायसस्य उपरि गता। द्वाररक्षकस्य दृष्टिः वृक्षस्य वायसस्य कोटरे गता वायसस्य उपरि गता, नाम वायसः आभरणं चोरयित्वा गच्छति। यदा सः वायसः गच्छति तदानीं द्वाररक्षकः किं करोति, सः तं वायसं पश्यति आम् न वा? तदानीं सः द्वाररक्षकः तदा वदतु, भवती वदतु। तदा द्वाररक्षकाः लगुडेन कोटरस्य मध्ये सर्पं निहतवान् कोटरस्य मध्ये स्थितं सर्पं हतवान् कोटरस्य अथवा ताडितवान्। कोटरस्य मध्ये स्थितः सर्पं हतवान् स्थितं सर्पं, स्थितं सर्पं हतवान् एवम् आवरणं आनीतवान् ततः एवम् आनीतवान् आभरणं ततः आनीतवान्। बहु सम्यक् उक्तं, बहु सम्यक् उक्तवती भवती। साधुवादाः। उत्तमम्, उत्तमः प्रयासः आसीत् भवत्याः। धन्यवादः। अन्यः कश्चित् वक्तुमिच्छति? अन्यः कश्चित् वक्तुमिच्छति? वासुदेव महोदयः एकामेव कथां पाठितवान्। आम् महोदय। एकामेव कथां पाठितवान्। अस्तु, अन्यः कश्चित् वक्तुमिच्छति? अंकिता भगिनी, भवती कथमस्ति? अंकिता भगिनी शृणोति? आम् महोदय। शब्दं शृणोति? भवती कथमस्ति? कुशली अस्ति वा नास्ति वा? अस्ति। हरि ओम्। भवती कुशली अस्ति? अहं कुशली अस्मि, वदतु। वदतु, अहं कुशली अस्मि। अहं कुशली अस्मि। पूर्वस्मिन् दिवसे अहं किं स्मरन्ति? अस्मि, वयं स्मः। पाठितवान्? स्मरन्ति भवन्तः? हरि ओम्। न श्रूयते। न श्रूयते? मम शब्दः न श्रूयते? इदानीं श्रूयते। इदानीं श्रूयते। अहं मध्- दिवसे अहं पाठितवान् खलु? पूर्वस्मिन् दिवसे अहं पाठितवान्।
अहमस्मि आवां स्वयं स्मः पाठितवान् वा अहमस्मि आवां स्वः वयं स्मः पाठितवान् आम् आम् महोदय अहं खादामि आवां खादावः खादामः वयं खादामः वयं खादामः अहं गच्छावः वयं गच्छामः गच्छामः पाठितवान् भवन्तः स्मरन्ति आम् आम् स्मरन् तुहिनः स्मरति आम् तुहिनः स्मरति सर्वे स्मरन्ति तत् सर्वदा स्मरणीयम् केवलं स्मरणेन न भवति प्रयोगः अपि करणीयः अवगतवन्तः आम् महोदय शोभनं दीपान्विता भगिनी भवती किमपि न वदति भवती दीपान्विता भगिनी आम् महोदय भवती कुशली अस्ति अहं कुशली अस्मि शोभनम् पूर्वस्मिन् दिवसे संस्कृतेन सम्यक् सम्भाषणं कर्तुम् अहं 4 सोपानानि उक्तवान् भवन्तः स्मरन्ति आम् महोदय तानि तानि सोपानानि श्रवणं पाठनं लेखनं सम्भाषणम् सोपानानि एतानि 4 विषयानि श्रवणं पाठनं न पठनं एतानि 4 सोपानानि तर्हि भवन्तः तस्य अभ्यासं कृतवन्तः नाम संस्कृतस्य किञ्चित् श्रवणं कृतवन्तः न महोदय अहं तु 4 सोपानानि उक्तवान् किं भवन्तः तेषां सोपानानाम् उपयोगं कृतवन्तः संस्कृतस्य किञ्चित् श्रवणं संस्कृतस्य किञ्चित् लेखनं संस्कृतस्य किञ्चित् पठनं संस्कृतेन किञ्चित् सम्भाषणं किं भवन्तः कृतवन्तः किञ्चिदपि पठनं कृतवती अहं लेखनं पठनं च कृतवान् भवति भवान् लेखनं पठनं च कृतवान् अस्तु अन्ये 2 पठनं लेखनं पठनं च कृतवती न कृतवती भवती लेखनं पठनं च कृतवती अंकिते भगिनी भवती आम् महोदय भवती लेखनं पठनं श्रवणं सम्भाषणम् एतेषु 4 किं कृतवती लेखनं कृतवती वा पठनं कृतवती वा श्रवणं कृतवती वा सम्भाषणं कृतवती वा एकस्मिन् सप्ताहे मम एकः वर्गः भवति एकस्मिन् सप्ताहे मम कति वर्गाः भवन्ति एकः वर्गः एकः भवति केवलं पठनेन संस्कृतं महोदय न श्रूयते तर्हि नष्टे समस्या कथं जायते अद्य अपराह्नेऽपि समस्या आसीत् न जाने कथं भवति
परन्तु मम नेट्वर्क् बहु सम्यक् अस्ति। इदानीं श्रूयते? आम्, इदानीं श्रूयते। इदानीं श्रूयते। तर्हि एकस्मिन् सप्ताहे एकस्मिन् वर्गे न किमपि सम्भवेत्। अर्थात् भवन्तः यदि संस्कृतं मुखे आनेतुं संस्कृतेन किञ्चित् किञ्चित् सम्भाषणं करणीयम्। गृहे तु बहूनि वस्तूनि सन्ति। वस्तुभिः सह भवन्तः वार्तालापं कुर्वन्तु। तदानीं संस्कृतं किञ्चित् किञ्चित् आगमिष्यति। अवगतवन्तः? आम् महोदय। मम पार्श्वे एकं चित्रम् अस्ति, भवन्तः पश्यन्ति? आम्। किं लिखितमस्ति? समयसूची दृश्यते। समयसूचिः दृश्यते। समयसूचीं पश्यामि। उपरि अस्य उपरि किं लिखितम्? अस्य उपरि किं लिखितमस्ति? स्पष्टं न दृश्यते। सर्वे वदन्तु। न दृश्यते। सर्वेषाम् अन्म्यूट्। न दृश्यते? इदानीं दृश्यते? दृश्यते? आम्। मम आम् महोदय। दिनचरी। मम दिनचरी। सर्वेषाम् अन्म्यूट् भवतु। मम दिनचरी। दिनचरी नाम दिनचरी पदस्य कः अर्थः? रूटीन्। डेली रूटीन् नाम प्रातः आरभ्य रात्रिपर्यन्तम् अहं किं किं करोमि तस्य एका हि अस्ति। अहम् एकवारं पठामि, भवन्तः पश्यन्तु, तदा भवन्तः सर्वे वदिष्यन्ति। अहं पठामि, आदौ प्रातः पर्यन्तं पठिष्यामि। प्रातः पर्यन्तं। प्रातः या सूचिः अस्ति तां सूचीम् अहं पठामि। शृण्वन्ति भवन्तः? मम शब्दं शृण्वन्ति? आम् शृणोमि। सम्यक्, शोभनम्। अस्तु, क्लेशः भवति चेत् भवन्तः वदन्तु। अस्तु। तर्हि किमस्ति? मम दिनचरी। प्रातः यद् लिखितमस्ति, प्रातः लिखितमस्ति न वा? प्रातः उपरि दृश्यते? चित्रं दृश्यते? आम्। प्रातः लिखितमस्ति। तर्हि अहं सर्वत्र प्रातः इति योजयामि। तर्हि अहं वदामि, अहं प्रातः 5 6 वादनपर्यन्तम् अहं प्रातः 5 6 वादनपर्यन्तं योगासनं करोमि। अहं 5 6 वादनपर्यन्तं किं करोमि? अहं प्रातः 5 6 वादनपर्यन्तं योगासनं करोमि। अहं प्रातः 6:30 7 वादनपर्यन्तं अध्ययनं करोमि। अहं 6:30 7 वादनपर्यन्तम् अध्ययनं करोमि। अहं 7:30 8 वादनपर्यन्तं स्नानं करोमि। अहं 7:30 8 वादनपर्यन्तं स्नानं करोमि। अहं
अहम सपाद अष्टवादनात् सपाद अष्टवादनात् सार्ध अष्टवादनपर्यन्तं पूजां करोमि। अहं सपादाष्टवादनात् सार्ध अष्टवादनपर्यन्तं पूजां करोमि। अहं नववादनात् सार्धदशवादनपर्यन्तं गृहकार्यं करोमि। अहं सार्धदशवादनपर्यन्तं गृहकार्यं करोमि। अहम् एकादशवादनात् पादोनपञ्चवादनपर्यन्तं विद्यालयं गच्छामि। अहम् एकादशवादनात् पादोनपञ्चवादनपर्यन्तं विद्यालयं गच्छामि। अवगतवन्तः? आम् महोदय। महोदय। आम्। सर्वे अवगतवन्तः? कृष्णप्रिया भगिनी समयं पाठितवती आसीत्? आम्। समयं पाठितवती? आम्। आम् महोदय। भवन्तः आम् सर्वे महोदय। समयं जानन्ति? आम् आम्। तर्हि अत्र भवतां क्लेशः न भविष्यति खलु? अस्तु। No. आदौ नास्ति। अस्तु, अंकिता भगिनी भवती वदतु आदौ। अंकिता भगिनी शृणोति? आम् महोदय। वदतु। पञ्चवादनात् षष्ठवादनपर्यन्तम् अहं पञ्चवादनात् शृणोति? मम शब्दं शृणोति? हरि ओम्। अहं पञ्चवादनात् षड्वादनपर्यन्तं योगासनं करोमि। अनन्तरं न दृश्यते। न दृश्यते? दृश्यते इदानीं? समयः न दृश्यते। सार्ध षड्वादन सप्तवादन 6:30 থেকে 7। सार्ध षड्वादनात् सप्तवादनपर्यन्तम् अध्ययनं करोमि। सार्ध सप्तवादनात् अष्टवादनपर्यन्तं स्नानं करोमि। सपाद अष्टवादनात् सार्ध अष्टवादनपर्यन्तं पूजां करोमि।
হুম নব 9 থেকে 10:30। नववादनात् হুম सार्धदशवादनपर्यन्तं গৃহকার্য। गृहकार्यं करोमि। হুম एकादशवादनात् 11 থেকে হুম पादोनो হুম पञ्चवादनात् विद्यालयं पादोन पञ्चवादनपर्यन्तं विद्यालयं स्थितामि। विद्यालयं गच्छामि अथवा विद्यालये भवामि। आं महोदय। अहम् 11 पादोन पञ्चवादनपर्यन्तं विद्यालये भवामि। दीपान्विता भगिनी भवती वदतु। वादनात् सार्ध केवलं पञ्चवादनमस्ति। पञ्चवादनात् पञ्चवादनात् हम्म, न दृश्यते महोदय। न दृश्यते। 5 থেকে 6, 5 থেকে 6, 5 থেকে 6 যোগাসন। पञ्चवादनात् षड्वादनपर्यन्तम् अहं योगासनं करोमि। हम्म सार्धषड्वादनात् सप्तवादनपर्यन्तम् अहम् अध्ययनं करोमि। सार्धसप्तवादनात् अष्टवादनपर्यन्तम् अहं स्नानं करोमि। सपादो अष्टवादनात् सार्ध अष्टवादनपर्यन्तम् अहं पूजां करोमि। नववादनात् सार्धदशवादनपर्यन्तम् अहं गृहकार्यं करोमि। एकादशवादनात् पादोनपञ्चवादनपर्यन्तम् अहं विद्यालयं तिष्ठामि। विद्यालये भवामि अथवा विद्यालये तिष्ठामि। अस्तु, इदानीं तुहीनः आं महोदय। भवान् सायं यद् अस्ति खलु, सायं आम् ततः वदतु। महोदय 5:15 থেকে 6:15। যেমন सपाद 8:15-তে আমি কি বললাম? হ্যাঁ, सपाद पञ्चवादनतः षट् पञ्चवादनतः सपाद पञ्चवादनतः सपाद षट्वादनपर्यन्तम् अहं क्रीडामि। अनन्तरं महोदय न पश्यामि। 6:30 থেকে 8 পর্যন্ত অভ্যেস। सार्धषट्वादनतः अष्टवादनपर्यन्तम् अहम् अभ्यासं करोमि। अनन्तरं 8-10 থেকে 9 এটা কি হবে?
दशाधिकाष्टवादनात् नववादनपर्यन्तम् अहं भोजनं करोमि। हाँ बोलो। दशाधिक अष्टवादनात् नववादनपर्यन्तम् अहं भोजनं करोमि। अनन्तरं महोदय न पश्यामि। 9:45 থেকে 5টা পর্যন্ত নিদ্রা। पादनदशवादनतः पञ्चवादनपर्यन्तम् अहं निद्रां करोमि। सम्यक्। देविका भगिनी। महोदय भवती सायं वदतु। सायं या सूचिः अस्ति तां सूचिं वदतु। सायं पञ्चवादनात् 5টা 15 থেকে 6টা 15 পর্যন্ত ক্রীড়া। अहं सायं सपाद पञ्चवादनात् सपाद षट्वादनपर्यन्तं क्रीडां करोमि। अतः परं किं वदामि? তারপরে अच्छा 6:30 থেকে 8টা পর্যন্ত অভ্যাস। अस्तु अस्तु। सार्धषट्वादनात् अष्टवादनपर्यन्तम् अहम् अभ्यासं करोमि। अहं सायं दशाधिक अष्टवादनात् नववादनपर्यन्तं भोजनं करोमि। अहं सायं दशवादनात् पञ्चवादनपर्यन्तं किं करोमि? न दृश्यते। निद्रां करोमि। अहं पादोनदशवादनात् पञ्चवादनपर्यन्तं निद्रां करोमि। शोभनम्। भवन्तः सर्वे उत्तमं प्रयासं कृतवन्तः। शोभनं, सम्यक्। अस्तु, भवतां प्राथमिकस्तरे किं द्विवचनस्य पठनमासीत्? आम्। द्विवचनस्य पठनमासीत्। आम्। बालकः गच्छति। बालकौ गच्छतः। बालकाः गच्छन्ति। बालिका खादति। बालिके खादतः। बालिकाः खादन्ति। तुहिनः पश्यति। तुहिनो वदन्तु। पश्यतः। तुहिनाः पश्यन्ति। तुहिनाः पश्यन्ति। तुहिनः पश्यति। तुहिनौ पश्यतः। तुहिनाः पश्यन्ति। युष्मत् शब्दस्य पाठः आसीत्। आम् महोदय। युष्मत् शब्दस्य अपि पाठः आसीत्। तर्हि त्वं पठसि। युवां पठतः। यूयं पठथ। अत्र विसर्गः नास्ति। पठथः न, पठथ। त्वं खादसि। युवां यूयं खादथ। यूयं खादथ। त्वं स्मरसि। युवां स्मरतः।
यूयं यूयं स्मरथ यूयं मरथ स्मरथ यूयं स्मरथ त्वं हससि युवां हसतः हसथः यूयं हसथ यूयं हसथ ददाति पाठ आसीत् आम् रामः ददाति रामो दत्तः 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 रामाः रामः ददोति ददति वदति ददति रामः ददति रामो दत्तः रामाः ददति रामाः ददति त्वं ददासि युवां वदथः ददासि दत्तः ददासि दत्तः दत्तः ददथः न दत्तः दत्तः यूयं दत्थ यूयं दत्थ तथा सम्यक् शोभनम् तर्हि त्वं ददासि युवां दत्तः यूयं दत्थ इतोपि कति लकाराः पाठिताः कति लकारान् भवन्तः पठितवन्तः কোন কোন লকার পড়েছো লট লকার পড়েছো লট লকারं पठितवान् आम् आं महोदय आं महोदय लोट लकारं पठितवान् आं लोट महोदय लकारं पठितवान् लोट लकारं पठितवान् यथा वदन्तु खादतु खादतां खादतु खादन्तु खादन्तु खादतु खादतां खादन्तु हसतु हसतां हसन्तु हसतु हसतां हसन्तु पश्यतु पश्यतां पश्यतां पश्यन्तु पश्यन्तु गच्छतु गच्छतां गच्छन्तु स्मरतु स्मरतां स्मरन्तु सर्वे वदन्तु सर्वे वदन्तु क्रीडतु क्रीडतां क्रीडतां क्रीडन्तु धावतु धावतु धावतां धावतां धावन्तु नयतु नयतां नयन्तु नयतु नयतां नयन्तु पुनः त्वं हस युवां त्वं हस युवां हसतां हसतं यूयं हसत यूयं हसत हसत खाद खादतां खादतं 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 खादत सर्वे वदन्तु हस हसतां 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 हसतं हसत वद वदतां वदतां वदत वदतां न वदतं वदत त्वं वद युवां वदतं यूयं वदत वदतं तं तं अवगतवन्तः
वद वदतं वदत वद वदतं वदत हस हसतं हस हसत हस हसतं क्रन्द हस हसतं हसतं क्रन्दत क्रन्द क्रन्दतं क्रन्दत धाव धावतं धावत धावत धावतं धावत गच्छ गच्छतं गच्छतं गच्छत गच्छत पश्य पश्यतां पश्यतां पश्यत ताडय ताडयतं ताडयत ताडयत ताडयतं ताडयत तर्जय तर्जय तर्जयतं तर्जयतं तर्जयत तर्जयतं तर्जयत पुनः अस्ति महोदय न श्रूयते महोदय किं न श्रूयते अधुना श्रूयते हरि ओम् अधुना श्रूयते तर्हि भवन्तः सर्वे अवगतवन्तः एतत् सर्वं भवन्तः जानन्ति जानन्ति खलु इदानीं इदानीं जानामि। ज्ञातवती किञ्चित् किञ्चित् इदानीं ज्ञातवती इदानीं किञ्चित् किञ्चित् इतोपि ज्ञातवती वा पूर्वमपि भवन्तः जानन्ति स्म खलु তোমরা আগেও জানতে তো এগুলো কৃষ্ণপ্রিয়া দি তো তোমাদের পড়িয়েছে आम् सर्वं सर्वं सा महोदया पाठितवती खलु पुनः इदानीं तर्हि पूर्वस्मिन् वचने अहं खादामि आवां खादावः वयं खादामः इदानीं किञ्चित् तस्य अभ्यासं कुर्मः तर्हि खादति खादति खादतः खादन्ति खादसि खादथः खादथ खादामि खादावः खादामः तर्हि पठति पठतः पठन्ति पठतः पठन्ति पठतः पठन्ति पठसि पठतः पठत पठसि पठतः पठत पठामि पठावः पठामः पठामः हसति हसतः हसता हसन्ति हसन्ति हससि हसथा हसथ सन्ति हसामि हसावा हसामि हसामि हसामः पश्यति पश्यति पश्यतः पश्यन्ति पश्यसि पश्यथः पश्यथः पश्यथ पश्यामि पश्यावः पश्यामः पश्यामः पश्यामि पश्यावः पश्यामः अवगतवन्तः तर्हि আমরা যাব আমরা যাচ্ছি किं भविष्यति আমরা যাচ্ছি वयं गच्छामः वयं गच्छामः वयं गच्छामः তুমি হাসছো তুমি হাসছো त्वं त्वं हससि हससि त्वं হাসসি তোমরা দুজনে কাঁদছো जुवा युवं क्रन्दथः दीपिका भगिनी सम्यक् उक्तवती युवां यूयं न युवां युवां किं भविष्यति युवां हसथः क्रीडथः युवां क्रीडतः
আমরা দুজন দৌড়চ্ছি। আমরা দুজন দৌড়চ্ছি। आवाम धावावः किं भविष्यति? हम्म, आवाम आवां धावावः आवां धावा- आवां- अवगतः? किं भवन्तः आं महोदय रोचते? वर्गः कथमस्ति? उत्तमम् अस्ति शोभनम् अस्ति सम्यक् शोभनमस्ति धन्यवादाः। अस्तु, तर्हि इदानीं लोट् लकारस्य किञ्चित् अभ्यासं कुर्मः। लिखतु, लिखतां, लिखन्तु। लिख, लिखतं, लिखत। लिखानि, लिखावः, लिखामः। तर्हि पठतु, पठतु, पठतां पठतां पठन्तु पठतां, पठन्तु। पठ, पठतां पठतां पठतः पठानि पठानि पठावः पठामः अत्र विसर्गः नास्ति, विसर्जनीयः नास्ति। पठानि, पठाव, पठाम। पठानि, पठाव, पठाम। शृण्वन्ति? श्रुतवन्ति? শব্দম শুনি অন্তঃ শব্দ শুনতে পাচ্ছো আমার কথা নাকি কেটে কেটে যাচ্ছে? हरि ओम। मध्ये শোনা যাচ্ছে? मध्ये मध्ये समस्या भवति केटे केटे जाच्छे इति संस्कृतभाषायां किं वदामि किञ्चित् शब्दस्य कष्टं। कर्तनं भवति। कर्तनं शब्दस्य कर्तनं भवति हम्म, मध्ये मध्ये सर्वदा न भवति मध्ये मध्ये शब्दस्य कर्तनं भवति अस्तु, इदानीं इदानीं सम्यक् अस्ति? इदानीं सम्यक् अस्ति महोदय आज থেকে সংস্কৃত ভাষায়া কিম ভবতি आज থেকে সংস্কৃত ভাষায়া अद्य आरभ्य, अद्य आरभ्य, अद्य आरभ्य अद्य आरभ्य। अद्यतन शब्दस्य अर्थ किम् अद्यतन नाम आज के, अस्तु आज के। अस्तु, तर्हि तर्हि किमासीत्? लिखतु, लिखतां, लिखतु, लिखतां, लिखन्तु लिखन्तु। लिख, लिख, लिखतां लिखत तं लिखत लिखानि, लिखानि लिखावः लिखामः नमति, नमतां नमति, नमतां नमतां, नमन्ति नमति হলে কি হবে? नमति, नमतः, नमन्ति। नमति बोले আমি अहं नमति इति उक्तवान् खलु, नमतु इति न उक्तवान्। आम् तर्हि नमति, नमतां नमन्ति नमन्ति नमति, नमतः, नमन्ति। नवसि, नमसि, नमथः, नमथ। नमामि, नमावः, नमामः। नमतु, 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 नमतां नमन्तु नमन्तु नमन्तु। नम, नमतां नमतां नमत नमानि, नमानि नमामः नमामः लोट् लकारे उत्तमपुरुषस्य
पुरुषस्य प्रयोगः कदा भवति? सामान्यतः यदा अहम् उपदेशं करोमि, त्वं हस, तदानीं सः हसति, हि हि हि। त्वं गाय, तदानीं सः गानं करोति, करोति न वा? तुहिन त्वं वद, तदानीं तुहिनः वदति न वा? दीपान्विते त्वम् उपविश, तदानीं दीपान्विता उपविशति। अंकिते त्वं पश्य, तदानीम् अंकिता पश्यति। तथैव अहम्, इदानीं लोट् लकारस्य प्रयोगः उत्तमपुरुषे कथं भवति? चिन्तयन्तु। भवान् बहिः अस्ति, अत्र भवतः शिक्षकः अस्ति, भवान् तत्र बहिः अस्ति, अत्र भवतः शिक्षकः अस्ति, भवान् प्रकोष्ठं प्रविशतुम् इच्छति, तदानीं আমরা কি বলি তখন? স্যার আমি কি আসবো বলি কি না? বলি তো, वयं वदामः न वा? आम्। तदानीम् उच्यते महोदय अहम् आगच्छामि, अहम् आगच्छामि। তারপরে দেখো তোমাকে কেউ নিষেধ করেছে যে তুমি ওখানে তাকিও না, তুমি ওখানে দেখো না, তখন তুমি দেখার জন্য একটু অনুমতি চাইছো। জননী अहम पश्यामि, अहम पश्यामि। তোমাকে সবাই বলে যে তুই হাসবি না, সর্বে উক্তবন্তঃ ত্বম মা হাস, ত্বম মা হাস, তুমি হেসো না, এরকম করে আছো। বাংলাতে একটা মানে আমরা আমাদের যেখানে নিষেধ থাকে আমরা সেখানেই আগে প্রবর্তিত হই, তাই না? তখন বলে আমি একটু হাসি, अहम हसानि, अहम हसानि। तर्हि अहम अनुमतिं स्वीकरोमि। अवगतवन्तः? आम् महोदय। तदानीम् उत्तमपुरुषस्य लोट् लकारे उत्तमपुरुषस्य प्रयोगः भवति। अवगतवन्तः? आम् महोदय। आम्। उत्तमपुरुषस्य लोट् लकारस्य तदानीं भवति। तर्हि यदा अनुमतिर्भवति, अहम् आगच्छामि, अहं पश्यामि, अहं हसामि। अवगतवन्तः? अहं क्रीडामि, আমি কি একটু খেলতে যাব, আমি কি একটু খেলবো, अहं क्रीडामि। अवगतवन्तः? आम् महोदय। कः आशयः? सम्यक् शोभनम्। तर्हि कृष्णप्रिया भगिनी लट्लकारं पाठितवती, पुनः लोट् लकारं पाठितवती, लङ् लकारं पाठितवती, लङ् लकारं पाठितवती, लङ् लकार। तर्हि अभवत्, अभवताम्, अभवताम्, अभवता, अभवन्, अभवन्, अभवः, अभवाव, अभवाम, अभवम्, अभवाव, अभवाम। अहसत्, अहसत्, असताम्, आहसन्, अहसन्, अहसः, आहसतम्, आहसत, अहसत्, आहसम्, आहसाव, अहसाव, आहसाम, अहसाम। अवदत्, अवदत्, अवदताम्, अवदत, अवदन्, अवदः, अवदः, अवदतम्, अवदत।
अ वा शब्दस्य कर्तनं भवति महोदय स्पष्टं न श्रूयते क्लास করে আমি ফোন इदानीमपि न श्रूयते महोदय अन्तर्जालिकस्य समस्या भवति अन्ते प्रश्नक्लेशः भवति इदानीं श्रूयते हरि ओम् आं महोदय इदानीं श्रूयते हरि ओम् इदानीं श्रूयते इदानीं श्रूयते इदानीं श्रूयते अपश्यत् अपश्यत् पश्यताम् अपश्यत् अपश्यताम् अपश्यत् हरि ओम् हरि ओम् हरि ओम् हेलो सुना जाते ना हरि ओम् इदानीं श्रूयते महोदय तर्हि वदन्तु अपश्यत् अपश्यताम् अपश्यन् अपश्यत् अपश्यताम् अपश्यन् अपश्यः अपश्यताम् अपश्यताम् अपश्यत अपश्यम् अपश्यम् अपश्यताम् पश्याम अपश्यम् अपश्याव अपश्याम अनमत् अनमताम् अनमन् अनमन् अनमः अनमः अनमत अनमतम् अनमत अनम अनमम् अनमम् अनमाव अनमा बन व अनमाव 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 अनमत् अनमाम अनमत् शब्दस्य अर्थ किम् प्रणाम করেছিল अस्तु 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 ओ अच्छा নমস্কার করেছিল अच्छा अच्छा अस्तु अस्तु আমার म যখন উচ্চারণ করবে মকারस्य यदा उच्चारणं तदा म प थ अ फ म अनमत् अनमताम् अनमः
अनमतम, अनमत, अनमम, अनमाव, अनमाम। व तत्र ब अस्ति, व ब नहीं किया छे, व व अवगतवन्तः? आम् तर्हि किं भवति? अपतत्, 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 अपतताम्। पतन वदन्तु। अपतन्, अपतः, अपत अपतत अपततम अपतत अपतम अपताव अपताम अपतम् अपताव अवश्य, अपश्यताम् अपश्य, अपश्यन् अपश्यः अपश्यन् अपश्यवत् अपश्यत् अपश्यम् अपश्याव अपश्याम। अवश्य, वयं ज्ञातवन्तः। ज्ञातवन्तः। আমরা এখন लकारः महोदय शब्दस्य कर्तनं भवति पुनः शब्दस्य समस्या भवति। श्रूयते? इदानीं श्रूयते? महोदय आम् अस्तु, तर्हि इदानीं वयं পড়েছি লোট লকার লং লক, তাই তো? आम् लट् लोङ् तीन लकारान् पठितवन्तः खलु वयं? लट् लोट् लङ् पठितवन्तः। इदानीम् अहम् इतस्ततः गमिष्यामि। यथा वदन्तु पश्यति, पश्यति, पश्यतः, पश्यन्ति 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 पश्यसि, पश्यतः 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 पश्यामि पश्यामि, पश्यावः पश्यामः नृत्यतु, पश्यतु पश्यतां पश्यतां पश्यो पश्यतं पश्यत पश्यानि पश्यावः पश्यामः पश्यामः नृत्यतु, नृत्यतु, नृत्यतां नृत्यन्तु नृत्य नृत्यत नृत्यत। अनन्तरं नृत्यानि, नृत्यानि, हरि ओम्। आम् नृत्यानि नृत्यामः नृत्यामः नृत्यानि, लिखतु, लिखतु, खतां खतां शीघ्रं खतां लिखन्तु, लिख, लिख, लिखतं लिखत लिखानि लिखाव लिखानि, लिखानि लिखाव लिखामः पचति, पचति, पचति पचतां पचन्तु पचतः पचन्ति पचसि पचन्ति, पचसि पचतः पचतः पचामि पचावः पचामः अपठत्, अपठत् अपठताम् अपठन् पठताम् अपठन् अपठ अपठतम् अपठतम् अपठम् अपठत अपठाव अपठाम अपठम् अपठाव अपठाम अपठम् अपठाव
तर्हि भवन्तः सर्वे त्रीन् लकारान् शिक्षक अस्ति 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 न श्रूयते न श्रूयते महोदय। हरे इदानीं भवन्ति आम् इदानीं श्रूयते। इदानीं श्रूयते रेडियो आन् कुर्मश्चेत् श्रूयते इदानीं श्रूयते इदानीं श्रूयते आं महोदय श्रूयते। तर्हि शिक्षकः अस्ति कः अस्ति शिक्षकः कः अस्ति शिक्षकः अस्ति कः अस्ति शिक्षकः अस्ति शिक्षकः अस्ति अस्ति शिक्षकः तालः कः तालः तालः अस्ति कः अस्ति तालः अस्ति शिक्षकः तालं स्वीकरोति शिक्षकः किं स्वीकरोति शिक्षकः तालं स्वीकरोति शिक्षकः किं स्वीकरोति शिक्षकः तालं स्वीकरोति। चमसः कः चमसः चमसः शिक्षकः चमसं स्वीकरोति शिक्षकः किं स्वीकरोति शिक्षकः चमसं स्वीकरोति शिक्षकः चमसं चाकलेहः कः चाकलेहः पश्यन्ति भवन्तः कः आम् चाकलेहः शिक्षकः चाकलेहं स्वीकरोति शिक्षकः किं स्वीकरोति शिक्षकः चाकलेहं स्वीकरोति शिक्षकः चाकलेहं स्वीकरोति चषकः कः चषकः शिक्षकः चषकं स्वीकरोति शिक्षकः किं स्वीकरोति शिक्षकः शिक्षकः चषकं स्वीकरोति तर्हि कः अस्ति चाकलेहः अस्ति चाकलेहः अस्ति शिक्षकः चाकलेहं पश्यति शिक्षकः चाकलेहं पश्यति शिक्षकः किं पश्यति शिक्षकः चाकलेहं पश्यति किं पश्यति चाकलेहं पश्यति शिक्षकः किं पश्यति शिक्षकः चाकलेहं पश्यति चषकः कः चषकः शिक्षकः चषकं
पश्यति शिक्षकः कं पश्यति शिक्षकः चषकं पश्यति शिक्षकः शिक्षकः चषकं पश्यति शिक्षकः कं पश्यति चषकं पश्यति शिक्षकः कं पश्यति चषकं पश्यति चमसः चमसः शिक्षकः चमसं पश्यति शिक्षकः चमसं पश्यति शिक्षकः कं पश्यति शिक्षकः चमसं पश्यति शिक्षकः चमसं पश्यति तालः कः तालः शिक्षकः तालं पश्यति शिक्षकः कं पश्यति शिक्षकः तालं तालं पश्यति पश्यति शिक्षकः तालं पश्यति पश्यति शिक्षकः तालं स्थापयति शिक्षकः कं स्थापयति शिक्षकः तालं तालं स्थापयति स्थापयति तालं स्थापयति चमसः कः चमसः चमसः शिक्षकः चमसं स्थापयति शिक्षकः कं स्थापयति चमसं चमसं स्थापयति स्थापयति चषकः शिक्षकः चषकं स्थापयति शिक्षकः कं स्थापयति शिक्षकः चषकं शिक्षकः कं स्थापयति स्थापयति शिक्षकः चषकं शिक्षकः स्थापयति चषकं स्थापयति शिक्षकः चाकलेहं स्थापयति शिक्षकः कं स्थापयति शिक्षकः चाकलेहं स्थापयति चाकलेहं स्थापयति तर्हि चषकः चषकं चषकः चषकं चाकलेहः चाकलेहं कलेहं चाकलेहः चषकः चषकं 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 तालः तालं तालं शिक्षकः नश्यते हरि ओम श्रूयते अधुना किञ्चित् श्रूयते किञ्चित् श्रूयते क्लेशः इदानीं भवति? स्पष्टं भवति इदानीं स्पष्टं भवति स्पष्टमभवत् सम्यक् तर्हि तालः तालं शिक्षकः शिक्षकं शिक्षकः शिक्षकं शिक्षकं युवकः युवकं तरुणः तरुणं तरुणं वृक्षः वृक्षं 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 भक्तः भक्तं भक्तं पण्डितः पण्डितं पण्डितं सिंहः सिंहं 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 मार्जारः मार्जारः मर्यादं मार्जारं
अश्वः अश्वम अश्वम् अश्वम् अश्वं बालकः बालकम् बालकम् बालकं गजः गजम् गजम् उष्ट्रः उष्ट्रम उष्ट्रः उष्ट्रम् उष्ट्रम उष्ट्रं शुनकः शुनकम् नकम् शुनकं शुनकः शुनकं तर्हि अवगतवन्तः आम् आम महोदय आम् महोदय तर्हि अहम् अहं युवकं पश्यामि अहं वृद्धं पश्यामि अहं अहं रविवासरे अलीपुर मध्ये गतवान् कुत्र गतवान् अलीपुरे अलीपुर मध्ये अलीपुर मध्ये किमस्ति जन्तुशाला ग्रंथालय अस्ति जन्तुशाला जन्तुशाला अली तत्र तत्र एकः ग्रन्थ नाम तत्र ग्रन्थालयोऽपि अस्ति सेंट्रल लाइब्रेरी अस्ति न वा आम् आम परन्तु तत्र जनाः जन्तुशालां गच्छन्ति कुत्र गच्छन्ति जन्तुशालां गच्छन्ति न वा? अहं जन्तुशालां गत्वा उष्ट्रं दृष्टवान् गजं दृष्टवान् शिक्षकः गच्छति अश्वं पश्यति गजं पश्यति तर्हि भवन्तः अश्व जन्तुशालां गत्वा किं एकमेकं वाक्यं वदन्तु जन्तुशालां भवन्तः गतवन्तः आम अहं जन्तुशालां भवती गत्वा गतवती? व्याघ्रम् आम महोदय अहं जन्तुशालां गत्वा व्याघ्रं दृष्टवती व्याघ्रं भवती व्याघ्रं दृष्टवती तुहिना किं दृष्टवती किं दृष्टवान् तुहिना अहं जन्तुशालां गत्वा मयूरं दृष्टवान् मयूरं दृष्टवान् शोभनं दीपान्विते भवती किं दृष्टवती अहं जन्तुशालां गत्वा कूर्मं दृष्टवती कूर्मं दृष्टवती कूर्मः अस्ति तत्र आम् अस्ति महोदय कूर्मः अस्ति जन्तुशालायाम् अस्ति अस्ति तस्य आकारः विशालः अस्ति कूर्मस्य आकारः विशालः अस्ति क्षुद्रमस्ति कूर्मः विशालः अस्ति अंकिते भगिनी भवती जन्तुशालां गतवती आम् महोदय तत्र भवती किं दृष्टवती कं दृष्टवती अहं जन्तुशालां गत्वा सिंहं दृष्टवती सिंहं दृष्टवती श्रेया भगिनी अहं जन्तुशाले अश्वं जन्तुशाला दृष्टवती जन्तुशाले न भवति जन्तुशालायाम् इति भवति अहं जन्तुशालायां अहं जन्तुशालायां अश्वं दृष्टवती दृष्टवती भवती अश्वं दृष्टवती जन्तुशालायाम् अश्वः अस्ति अलीपुर मध्ये जन्तुशालायाम् अश्वः अस्ति
आम् अस्ति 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 अहं न दृष्टवान् अश्वं तु अहं न दृष्टवान् गजः अस्ति उष्ट्रः नास्ति तत्र आम् पुनः महोदय। अस्ति जन्तुशालायाम् अलिपुर मध्ये उष्ट्रः अस्ति ऊढ আছে उष्ट्रः नास्ति नास्ति उष्ट्रः नास्ति उष्ट्रः नास्ति सर्पः अस्ति गजम् अस्ति गजः अस्ति सर्पः सर्पः गजः अस्ति अस्ति व्याघ्रम् अस्ति व्याघ्रः अस्ति व्याघ्रः अस्ति व्याघ्रः अस्ति तर्हि भवन्तः अवगतवन्तः अहमिदानीं कां विभक्तिं पाठितवान् द्वितीया द्वितीया द्वितीयां विभक्तिं चमसः अस्ति चमसः अस्ति चमसौ तः चमसः अस्ति चमसः अस्ति चमसौ तः तः चमसौ तः चमसौ चमसौ स्तः तः तः चमसः अस्ति चमसः अस्ति चमसौ स्तः शिक्षकः चमसौ स्वीकरोति शिक्षकः कौ स्वीकरोति शिक्षकः कौ चमसौ स्वीकरोति स्वीकरोति शिक्षकः चमसौ स्वीकरोति तालः अस्ति तालः अस्ति तालौ स्तः कौ स्तः तालौ तः हलो स्तः तालौ तालः अस्ति तालः अस्ति तालौ स्तः शिक्षकः तालौ स्वीकुरुतः शिक्षकः कौ स्वीकुरुतः शिक्षकः तालौ स्वीकुरुतः शिक्षकः तालौ स्वीकुरुतः चाकलेहः अस्ति चाकलेहः अस्ति चाकलेहौ स्तः कौ स्तः चाकलेहौ स्तः चाकलेहौ स्तः शिक्षकः चाकलेहौ स्वीकुरुतः शिक्षकः कौ स्वीकुरुतः शिक्षकः चाकलेहौ स्वीकुरुतः चाकलेहौ स्वीकुरुतः चाकलेहौ स्वीकुरुतः चाकलेहः अस्ति चाकलेहः अस्ति चाकलेहौ स्तः कौ स्तः चाकलेहौ स्तः चाकलेहौ स्तः स्तः शिक्षकः चाकलेहौ पश्यतः शिक्षकः कौ पश्यतः शिक्षकः चाकलेहौ पश्यतः तालः अस्ति तालः अस्ति तालौ स्तः कौ स्तः तालौ स्तः स्तः तालौ स्तः शिक्षकः तालौ पश्यतः शिक्षकः कौ पश्यतः शिक्षकः तालौ पश्यतः पश्यतः शिक्षकः तालौ पश्यतः चमसः अस्ति चमसः अस्ति चमसौ चमसौ सर्वे वदन्तु चमसौ कसौ स्तः शिक्षकः
शिक्षकः चमसौ पश्यति। शिक्षकः कौ पश्यति? शिक्षकः चमसौ शिक्षकः चमसौ पश्यति। शिक्षकः चमसौ पश्यति। पश्यति। शिक्षकः चमसौ स्थापयति। शिक्षकः कौ स्थापयति? चमसौ शिक्षकः चमसौ स्थापयति। स्थापयति। शिक्षकः तालौ स्थापयति। शिक्षकः कौ स्थापयति? शिक्षकः तालौ स्थापयति। स्थापयति। शिक्षकः चाकलेहौ स्थापयति। शिक्षकः कौ स्थापयति? शिक्षकः चाकलेहौ स्थापयति। चाकलेहौ स्थापयति। तर्हि स्थापयति अस्य अर्थः कः? तर्हि राखा स्थापयति माने कि राखा। स्वीकरोति माने स्वीकरोति গ্রহণ করা। গ্রহণ করা। ফোন করা বা গ্রহণ। তাহলে তোমরা আমার অভিনয়ের দ্বারা বুঝতে পেরেছো যে আমি ক্রিয়াপদের দ্বারা কি বলতেছি? आम महोदय। आम महोदय। आं महोदय। शोभनम्। तर्हि चषकः चषकं चषकौ। चषकः चषकं चषकौ। शब्द হচ্ছে चषकः, प्रथमा विभक्तिতে चषकः। चषकं चषकौ। सॉरी, क्लास 2 তো আরেকটা ক্লাস ভেবে এটাও একটা গ্লাস, ঠিক আছে? चषौ। तर्हि चषकः चषकं चषकौ। तालः तालः तालौ। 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 चषकः चषकं चषको चषकौ। चषकं चषकौ। चषकौ। ग्रन्थः ग्रन्थं ग्रन्थौ। ग्रन्थौ। ग्रन्थः ग्रन्थं ग्रन्थौ। ग्रन्थौ। ग्रन्थं ग्रन्थौ। ग्रन्थं ग्रन्थौ। युवकः युवकः युवकं युवकौ। युवकः युवकं युवकौ। अश्वः अश्वं अश्वम् अश्वौ। अश्वौ। धनिकः धनिकं धनिकौ। धनिकं धनिकौ। धनिकं गौ। विदूषकः विदूषकं विदूषकौ। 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 नृपः नृपं नृपं नृपौ। नृपं नृपौ। मुशिकः मूषिकं मूषिकौ। मुशिकौ। लेखकः लेखकं लेखकं लेखकौ। लेखकौ। बालकः बालकं बालकं बालकौ। छागः छागं छागौ। छागौ। छागं छागौ। वृद्धः वृद्ध्यं वृद्धं वृद्धौ। वृद्धं वृद्धौ। वृद्धं वृद्धौ। युवकः युवकं युवकं युवकौ। युवकं युवकौ। तर्हि भवन्तः अवगतवन्तः? रोचते? आम्। वर्गः रोचते? अवगच्छन्ति? पाठयामि। आम् आं महोदय। कृष्णप्रिया भगिनी अपि बहु सम्यक् पाठयति। सा भगिनी बहु सम्यक् पाठयति, न वा?
आं महोदय। आं महोदय। भगिनीरपि इत्थं पाठयति खलु? भगिनी अपि इत्थं पाठयति न वा? आम्। ইনিও তো এইভাবে পড়ান না? आम्। आम्। तर्हि इदानीं तर्हि चिन्तयन्तु, चमसः अस्ति, चमसौ स्तः चमसौ स्तः চিন্তয়ন্তু, তোমরা ভেবে নাও। ঠিক আছে, আমার কাছে সবকিছু জিনিস নেই, তাই কিছু জিনিস আমি ভেবে নিতে বলবো। ভেবে নেওয়ার জন্য আমি বলবো চিন্তয়ন্তু। ঠিক আছে, তার মানে তোমরা ভেবে নেবে। ঠিক আছে, ওই জিনিসটা ওটা। ঠিক আছে, আমরা কল্পনা করবো এখানে। आम्। ঠিক আছে, तर्हि चमसः अस्ति, चमसौ स्तः चमसौ स्तः चमसाः सन्ति सन्ति चमसाः सन्ति, चमसाः सन्ति। सन्ति। शिक्षकः चमसान् स्वीकरोति। शिक्षकः कान् स्वीकरोति? शिक्षकः चमसान् स्वीकरोति। करोति शिक्षकः चमसान् स्वीकरोति। शिक्षकः तालः अस्ति, तालौ स्तः। तालौ स्तः चिन्तयन्तु एषोऽपि तालः। तर्हि तालाः तालाः सन्ति। शिक्षकः तालान् स्वीकरोति। तालान् सन्ति। स्वीकरोति। तालान् शिक्षकः तालान् करोति। स्वीकरोति शिक्षकः तालान् तालान् स्वीकरोति चषकः अस्ति, एषोऽपि चषकः। चषकौ स्तः। कौ स्तः? एषोऽपि चषकौ चषकः। तर्हि चषकः चषकाः सन्ति। सन्ति। के सन्ति? चषकाः सन्ति। सन्ति चषकाः सन्ति। शिक्षकः चषकान् स्वीकरोति। शिक्षकः कान् स्वीकरोति? शिक्षकः शिक्षकः स्वीकरोति। स्वीकरोति चषकान् पश्यति। चषकः कान् पश्यति? चषकान् पश्यति। चषकान् पश्यति शिक्षकः चषकान् पश्यति। शिक्षकः तालान् पश्यति। शिक्षकः कान् पश्यति? तालान् तालान् पश्यति शिक्षकः चमसान् पश्यति। शिक्षकः कान् पश्यति? शिक्षकः शिक्षकः चमसान् पश्यति। चमसान् पश्यति पश्यति। शिक्षकः चषकान् स्थापयति। शिक्षकः कान् स्थापयति? शिक्षकः चषकान् चषकान् स्थापयति शिक्षकः तालान् स्थापयति। शिक्षकः कान् स्थापयति? तालान् शिक्षकः स्थापयति चमसान् स्थापयति। शिक्षकः कान् स्थापयति? शिक्षकः चमसान् स्थापयति। तर्हि चषकः चषकं चषकौ चषकान्। वदन्तु। ग्रन्थः ग्रन्थं ग्रन्थौ ग्रन्थान् ग्रन्थौ ग्रन्थान् ग्रन्थः ग्रन्थं ग्रन्थौ ग्रन्थान्। युवकः
युवकं युवकं युवकौ युवकान् आन् धनिकः धनिकौ धनिकौ खनिकान् खनिकान् धनिकान् ताः तालान् शुनकः शुनकं शुनको शुनकौ शुनकान् शुनकान् विदूषकः विदूषकं विदूषकौ विदूषकान् चमसः चमसं चमसो चमसान् धनकोशः धनकोशान् वृद्धः वृद्धं वृद्धौ वृद्धान् वृद्धौ वृद्धान् अश्वः अश्वौ अश्वान् उष्ट्रः उष्ट्रौ उष्ट्रान् उष्ट्रौ उष्ट्रान् अवगतवन्तः इदानीं अहं केवलं प्रथमाविभक्तिर्वदिष्यामि भवन्तः द्वितीयाविभक्तिं योजयतु अहं संख्याम् अत्र दर्शयामि एकम नाम একটি ঠিক আছে দুই দেখালে দুটি বুঝবে ঠিক আছে তিন দেখালে তিন বুঝবে যেমন ধরো শিক্ষকः অশ্বः পশ্যতি একটা অশ্ব তাহলে কি ভবিষ্যতি শিক্ষকः অশ্বম পশ্যতি ये দুটো দেখায় শিক্ষকः অশ্বৌ পশ্যতি সে তিনটে দেখালে বা পাঁচ দেখালে বহুবচন দেখালে শিক্ষকः অশ্বান পশ্যতি বুঝতে পেরেছো शिक्षकः छात्रः तर्जयति शिक्षकः छात्रः शिक्षकः छात्रौ छात्रौ तर्जयति जननी शुनकः ताडयति ताडयति जननी शुनकान् ताडयति जननी शुनकान् ताडयति मार्जारः मूषिका खादति मार्जारः मूषिकौ खादति मार्जारः मूषिकौ खादति जनकः पुत्रः पश्यति जनकः पुत्रं पश्यति वृद्धः चन्द्रः पश्यति वृद्धः चन्द्रं पश्यति छात्रः चषकः नयति छात्रः नयति छात्रः चषकान् नयति शिक्षकः अश्वः पश्यति शिक्षकः अश्वान् पश्यति तर्हि भवन्तः ज्ञातवन्तः तर्हि किं जातम् अश्वः अश्वान् युवकः युवकान्
वृद्धः वृद्धं वृद्धं वृद्धौ वृद्धन् रामः रामं रामौ रामान् छात्रः रामः नमति छात्रः रामं नमति छात्रः रामं नमति तर्हि भवन्तः ज्ञातवन्तः आम् महोदय। इदानीं भवतां कुत्रापि संशयः अस्ति चेत् पृच्छतु। इदानीं कापि समस्या अस्मिन् वर्गे भवतां लाभः भवति। बहूनि लाभानि भवन्ति महोदय। सम्यक् लाभः रूपेण भवति। शिक्षामि। सम्यक् समीचीनम्। ते भवतां कापि अधुनापि इतोपि 4 निमेषाः अवशिष्टाः सन्ति। यदि भवतां कापि जिज्ञासा अस्ति, किमपि ज्ञातुम् इच्छन्ति, जिज्ञासा अस्ति चेत् भवन्तः पृच्छन्तु। महोदय संस्कृते वदतु। क्लास् संस्कृतम् इति वर्गं वर्गः 7, 6 इत्यस्य शब्दस्य कक्षा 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 तर्हि अहं एतत् वदामि चेत् षष्ठकक्षा यदि श्रेणी षष्ठी भवती आकल्येन वदति चेत् अहं 6 कक्षायां पठामि अथवा अहं 6ठ्यां कक्षायां पठामि। क्लास 7 चेत् अहं 7म्यां कक्षायां पठामि। अस्तु। श्रेणी सप्तमी एतत् किं श्रेण्याम् इत्यपि वक्तुं भवन्तः शक्नुवन्ति। जो क्लास 11 चेत् अहम् 11 श्रेण्यां पठामि। पुस्तिकाया उपरि अहं लिखामि। पुस्तिकाया उपरि अहं लिखामि दिनाङ्क, डेट् इति दिनाङ्क, विषयम् इति संस्कृतं, विषयम् इति संस्कृतं, श्रेणी सप्तमी, विषयः संस्कृतं, विषयं न विषयः, विषयः संस्कृतः, श्रेणी संस्कृतं, विषयः संस्कृतं, श्रेणी सप्तमी। क्लास 7 चेत् सप्तमी, 8 चेत् अष्टमी, 9 चेत् नवमी। श्रेणी भवति अथवा कक्षा भवति? कक्षा भवति। कक्षा सप्तमी, कक्षा षष्ठी, कक्षा सप्तमी कक्षा, अष्टमी कक्षा, नवम दशम, नवमी कक्षा, दशमी कक्षा, एकादशी कक्षा, द्वादशी कक्षा। अस्तु अस्तु। अस्तु। प्रथमा कक्षा, द्वितीया कक्षा, प्रथमा कक्षा, द्वितीया, चतुर्थी कक्षा, पंचमी कक्षा, षष्ठी कक्षा। अस्तु, धन्यवादः। शोभनं। तेषु प्रयासाः अतीव उत्तमाः सन्ति। प्रयासाः भवतां सर्वेषां
अति तामयां दृष्टामति नासि सब यहाँ हम भक्तः अग्रे तम न श्रूयते महोदय। पुनः पुनः कथामयं सुते हेलो हेलो श्रूयते? आम् महोदय। हा, इदानीं श्रूयते। अस्तु तर्हि पुनः वयं मङ्गलवासरे मिलामः। पुनः ब्रह्मवासरे मङ्गलवासर इति ब्रह्मवासर